ओम् आदून इन्द्रक्षुमन्तन् चित्रम् ग्राभम् सङ्ग्रभाजा महाहस्ते विद्माहि विद्माहित्वा आदु वि कूर्मिन् तु वि वि मघम् तु न हि त्वा आशूरदेवा न भीमन्नगाम् वारयन्ते एतोन्विन्द्रंस्तवामेषा आनम् वस्व स्वराजम् न राधसावर्द्धिषन्नः प्रस्तो ओषदुपगासि आनम् अभिराधसा जुगुरत् आनो आभरदक्षिणेनाभिसंयेन प्रमृषा इन्द्रमानो वसोर्निर्भाक् उपक्रमस्व भरधिषाधिष्णो जना आनाम् अदा आशुष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रे एभिः स निः अस्माभिः सुतम् सनुहि सद्योजुवस्ते वाजा अस्मभ्यम् विश्वश्च इन्द्राः वशैश्च भक्षो जरन्ते गणानान्त्वा गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन् नोतिभिः सीदसादनम् निषु सी गणपते गणेषु त्वा मा न ऋते त्वत्क्रियते किञ्च नारे महामर्कम् मघवन् चित्रमर्च अभिख्यानो मघवन्नाधमानान् सखे बोधिपसुपते सखीनाम् रणम् कृधि रणकृत्सत्यसुष्मा भक्ते जिदा भजाराजे अस्मान् ॐ शान्तिः शान्तिः शान्तिः